ॐ अथ श्री गोपाल सहस्त्रनाम स्तोत्रम्। ध्यान। कस्तूरी तिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कंठे च मुक्तावली गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणिः फुल्लेन्दीवरकान्तिमिन्दुवदनं बर्हावतं सप्रियं श्रीवत्साङ्कमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनाङ्नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कलवेणुवादनपरं दिव्याङ्गभूषं भजे। स्तोत्रम्। ॐ क्लीं देवः कामदेवः कामबीजशिरोमणिः श्रीगोपालो महिपालः सर्ववेदाङ्गपारगः धरणीपाललोको धन्यः पुण्डरीकः सनातनः गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगजीवो जगद्धाता जगद्भर्ता जगद्वसुः मत्स्यो भीमः कुहू भर्ता हर्ता वाराहमूर्तिमान् नारायणो हृषिकेशो गोविन्दो गरुडध्वजः गोकुलेन्द्रो महाचन्द्रः सर्वरिप्रियकारकः कमलामुखलोलाक्षः पुण्डरीकस्वभावः दुर्वासः कपिलो भौमः सिन्धुसागरसङ्गमः गोविन्दो गोपतिर्गोत्रः कालिन्दीप्रेमपूरकः गोपस्वामी गोकुलेन्द्रो गोवर्धनवरप्रदः नन्दादिगोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः गजगामी गजोद्धारी कामी कामकलानिधिः कलङ्कहरितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः मालाकारः कृपाकारः कोकिलास्वरभूषणः रामो नीलाम्बरो देवो हलिदुर्दं मर्दनः सहस्राक्ष पुरीभेत्ता महामारी विनाशनः शिवः शिवः तमोभेत्ता बलारातिप्रपूजकः कुमारी वरदायी च वरेण्यो मिनकेतनः नरो नारायणो धीरो राधापतिरुदारधिः श्रीपतिः श्रीनिधिः श्रीमान् मापतिः प्रतिराजः वृन्दापतिः कुलग्रामी धामी ब्रह्म सनातनः रेवतीरमणो रामश्च अञ्जलश्चारुलोचनः रामायण शरीरोऽयं रामी रामः श्रियः पतिः शर्वरः शर्वरी शर्वः सर्वत्र शुभदायकः राधा राधयितो राधी राधाचित्तप्रमोदकः राधारतिसुखोपेतो राधामोहनतत्परः राधावशीकरो राधा हृदयाम्भोज षट्पदः राधालिङ्गनसम्मोहो राधानर्तनकौतुकः राधासज्जातसम्प्रीति राधाकामफलप्रदः वृन्दापतिः कौसनिधिः कोकशोकविनाशकः चन्द्रापतिश्चन्द्रपतिः चण्डकोदण्डभञ्जनः रामो दाशरथी रामो भृगवंशसमुद्भवः आत्मा रामो जितक्रोधो मोहो मोहान्धभञ्जनः वृषभानुर्भवो भावः काश्यपिः करुणानिधिः कोलाहलो हलिहाली
हेलिहल्धरप्रियः राधामुखाब्जमार्तण्डो भास्करो रविजो विदुः विधिविधाता वरुणो वारुणो वरुणीप्रियः रोहिणी हृदयानन्दी वासुदेवात्मजो बली नीलाम्बरो रोहिणेयो जरासन्धवधो मलः नागो नावाम्भो विरुदो वीरः वरदो वली गोपथो विजयी विद्वान् शिपिविष्टः सनातनः परशुराम वचो ग्राही वरग्राही श्रीगालः दमघोषोपदेष्टा च रथग्राही सुदर्शनः वीरपत्नी यशस्त्राता जराव्याधि विघातकः द्वारकावासतत्त्वज्ञो हुतासनवरप्रदः यमुनावेगसंहारी नीलाम्बरधरः प्रभु विभूषरासनो धन्वी गणेशो गणनायकः लक्ष्मणो लक्षणो लक्ष्यो रक्षो वंशविनाशनः वामनो वामनीभूतो वमनो वमनारुहः यशोदानन्दनः कर्ता यमलार्जुनमुक्तिदः उलूखली महामानी दामभद्वाह्वयी समी भक्तानुकारी भगवान् केशवो जलधारकः केशिहा मधुहा मोही वृषासुरविघातकः अघासुरविनाशी च पूतना मोक्षदायकः कुब्जा विनोदि भगवान् कंसमृत्युर्महात्मखी अश्वमेघो वाजपेयो गोमेधो नरमेधवान् कंदर्पकोटिलावण्य चन्द्रकोटिसुशीतलः रविकोटिप्रतीकाशो वायुकोटिमहाबलः ब्रह्मा ब्रह्माण्डकर्ता च कमलावाक्षितः प्रदः कमलाकमलाक्षश्च कमलामुखलोलुपः कमलाव्रतधारी च कमलाभः पुरन्दरः सौभाग्याधिकचित्तोऽयं महामायी महोत्कटः तारकारिः सुरत्राता मारीचक्षोभकारकः विश्वामित्रप्रियो दान्तो रामो राजीवलोचनः लङ्काधिपकुलध्वंसी विभीषणवरप्रदः सीतानन्दकरो रामो वीरो वारिधिबन्धनः खरदूषणसंहारी साकेतपुरवासनः चन्द्रावलीपतिः कूलः केशिकंसवधोमरः माधवो मधुहा माध्वी माध्वीको मधवो मधु मुञ्जाटवीगाहमानो धेनुकारीर्धरात्मजः वंशीवटविहारी च गोवर्धनवनाश्रयः तथा तालवनोद्वेषी भाण्डीवरनशङ्खः क्रीडावर्तकथाकारी वृषभानुसुतापतिः राधाप्राणसमो राधा वन्दना भजधूव्रतः गोपीरञ्जनदैवज्ञो लीलाकमलपूजितः क्रीडाकमलसन्दोहो गोपिकाप्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गीरङ्गमहीरुहः कामकामारिभक्तोऽयं पुराणपुरुषः कवि नारदो देवलो भीमो बालो बालमुखाम्बुजः अम्बुजो ब्रह्मसाक्षी च योगी दन्तवरो मनुः योगी दत्तवरो मुनिः ऋषभः पर्वतो ग्रामो नदी पवनवल्लभः पद्मनाभं सुरज्येष्ठो ब्रह्मा रुद्रहिभूषितः गणानां त्राणकर्ता च गणेशो ग्रहिणो ग्रही गणाश्रयो गणाध्यक्ष क्रोडीकृतजगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मधुरावल्लभो धुरी भ्रमरः कुन्तली कुन्ती सुरक्षी महामखी यमुना वरदाता च काश्यपस्य वरप्रदः शङ्खचूडवधो दामो
गोपीरक्षणतत्परः पञ्चजन्यकरो रामी त्रिरामी वनजोजयः फाल्गुनः फाल्गुनसखो विराधवधरारकः रुक्मिणीप्राणनाथश्च सत्यभामा प्रियङ्करः कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अंकुशो भूसरो भामो भामको भ्रामको हरिः सकलः शाश्वतो वीरो यदुवंशी शिवात्मकः पद्युमो बालकर्ता च प्रहर्ता दैत्यः प्रभुः महाधनो महावीरो वनमाला विभूषणः तुलसीदाम सौभाग्यो जालंधर विनाशनः सुरः सूर्यो मृकण्डश्च भास्करो विश्वपूजितः रविस्तमोहावह्निश्च वाण्डवो बलवानलः दैत्यदर्प विनाशी च गरुडो गरुडाग्रजः गोपीनाथो महीनाथो वृन्दानाथो वरोधकः प्रपञ्ची पञ्चरूपश्च लतागुल्मश्च गोपतिः गंगा च यमुना रूपो गोदावेत्रवती तथा कावेरी नर्मदा तापी गंडकी सरयुस्तथा राजसस्तामसः सत्त्वी सर्वांगी सर्वलोचनः सुधामयो मृतमयो योगिनी वल्लभः शिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्णुः सचीपतिः वंशी वंशधरो लोको विलोको मोहनासनः रवरावो रवो रावो बालो बलबलाहकः शिवो रुद्रो नलो नीलो लांगली लांगलाश्रयः पारदः पावनो हंसो हंसारूढ़ो जगत्पतिः मोहिनी मोहनो मायी महामायो महामखी वृषो वृषा कपिः कालः काली दमनकारकः कुब्जा भाग्यप्रदो वीरो रजक क्षयकारकः कोमलो वरुणो राजा जलजो जलधारकः हारकः सर्वपापघ्नः परमेष्ठी पितामहः खड्गधारी कृपाकारी राधारमण सुंदरः द्वादशारण्य संभोगी शेषनाग फलालयः कामः श्यामः सुखश्रिदः श्रीपतिः श्रीनिधिः कृतिः हरिर्हरो नरो नारो नरोत्तम इषुप्रियः गोपालिचित्तहर्ता च कर्ता संसारतारकः आदिदेवो महादेवो गौरीगुरुनाश्रयः साधुर्मधुर्विधुर्धाता भ्राता क्रूरपरायणः रोलम्बी च हयग्रीयो वानरारिर्वनाश्रयः वनं वनी वनाध्यक्षो महावन्द्यो महामुनिः शैमन्तकमणिप्राज्ञो विज्ञो विघ्नविघातकः गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रियः वर्धन्यो वर्धनो वर्धी वार्धिन्य सुमुखप्रियः वर्धितो वृद्धको वृद्धो वृन्दारक जनप्रियः गोपाल रमणी भर्ता सांबकुष्ठ विनाशनः रुक्मिणी हरणः प्रेम प्रेमी चंद्रावलीपतिः श्रीकर्ता विश्वभर्ता च नरो नारायणो बली गणो गणपतिश्चैव दत्तात्रेयो महामुनिः व्यासो नारायणो दिव्यो भव्यो भावुकधारकः सहस्रशं शिवं भद्रं भावुकं भाविकं शुभं शुभात्मकः शुभशास्ता प्रशास्ता मेघनादः ब्रह्मण्यदेवो दीनानामुद्धारक रणक्षमः कृष्णः कमलपत्राक्ष कृष्णः कमललोचनः कृष्णः कामी सदा कृष्णः समस्तप्रियकारकः नन्दो नन्दी महानन्दी मादी मादनकः किली मिली हिली गिली गोली
गोलो गोलालयो गुली, गुग्गुली मारकी साखी, वटः पिप्पलकः स्कृति, म्लेच्छः हालहर्ता च, यशोदा यश एव च, अच्युतः केशवो विष्णु, हरिः सत्यो जनार्दनः, हंसो नारायणो लीलो, नीलो भक्तिपरायणः, जानकी वल्लभो रामो, विरामो विघ्ननाशनः, सहस्रांशुर्महाभानु, वीरबाहुर्महोदधिः, समुद्रोब्धिरकूपारः, पारावारः सरित्पतिः, गोकुलानन्दकारी च, प्रतिज्ञापरिपालकः, सदा रामः कृपारामो, महारामो धनुर्धरः, पर्वतः पर्वताकारो, गयो गेयो द्विजप्रियः, कम्बलाश्वतरो रामो, रामायणप्रवर्तकः, द्योर्दिवो दिवसो दिव्यो, द्योर्दिवो दिवसो दिव्यो, भव्यो भवि भयापहः, पार्वती भाग्ययसहितो, भ्राता लक्ष्मीविलासवान्, विलासी साहसी सर्वे, गर्वी गर्वितलोचनः, मुरारिर्लोकधर्मज्ञो, जीवनो जीवनान्तकः, यमो यमादिर्यमनो, यामी यामविधायकः, वंशुली पांशुली पांशुः, पाण्डुअर्जुनवल्लभः, ललिता चन्द्रिका माली, माली मालाम्बुजाश्रयः, अम्बुजाक्षो महायक्षो, दक्षिश्चिन्तामणिः प्रभु, मणिर्दीर्णमणिश्चैव, केदारो वदराश्रयः, बदरीवनसम्प्रीतो, व्यासः सत्यवतीसुतः, अमरारिनिहन्ता च, सुधासिन्धुर्विदुधयः, चन्द्रो रवि शिवः शूली, चक्री चैव गदाधरः, श्रीकर्ता श्रीपतिः श्रीदः, श्रीदेवो देवकीसुतः, श्रीपतिः पुण्डरीकाक्षः, पद्मनाभो जगत्पतिः, वासुदेवो प्रमेयात्मा, केशवो गरुडध्वजः, नारायणः परं धाम, देवदेवो महेश्वरः, चक्रपाणिः कलापूर्णो, वेदवेद्यो दयानिधिः, भगवान् सर्वभूतेषु, गोपालः सर्वपालकः, अनन्तो निर्गुणोऽनन्तो, निर्विकल्पो निरञ्जनः, निराधारो निराकारो, निराभासो निराश्रयः, पुरुषः प्रणवातीतो, मुकुन्दः परमेश्वरः, क्षणावनिः सार्वभौमो, वैकुण्ठो भक्तवत्सलः, विष्णुर्दामोदरः कृष्णो, माधवो मथुरापतिः, देवकी गर्भसम्भूतो, यशोदावत्सलो हरिः, शिवः सङ्कर्षणः शम्भु, भूतनाथो दिवस्पतिः, अव्ययः सर्वधर्मज्ञो, निर्मलो निरुपद्रवः, निर्वाणनायको नित्यो, नीलजीमुतसन्निभः, कलाक्षयश्च सर्वज्ञ, कलाक्षयः सर्वज्ञः, कमलारूपतत्परः, ऋषिकेशः पीतवासो, वासुदेवप्रियात्मजः, नन्दगोपकुमारार्यो, नवनीतासनः प्रभु, पुराणपुरुषः श्रेष्ठः, शङ्खपाणिः सुवक्रमः, अनिरुद्धश्च चक्ररथः, सारङ्गपाणिश्चतुर्भुजः, गदाधरः सुरार्तिघ्नो, गोविन्दो नन्दकायुधः, वृन्दावनचरः शौरी, वेणुवाद्यविशारदः, तृणावर्तान्तको भीमो, साहसो बहुविक्रमः, शकटासुरसंहारी, वकासुरविनाशनः, धेनुकासुरसङ्घातः, पूतनारीनृकेसरी, पीतामहो गुरुः साक्षी, प्रत्यगात्मा सदाशिवः, अप्रमेयः प्रभुप्राज्ञो, अप्रतर्क्य स्वप्नवर्धनः, क्षीराब्धिशयनो धाता, लक्ष्मीवान् लक्ष्मणाग्रजः, धात्रीपतिरमेयात्मा, चन्द्रशेखरपूजितः,
लोकसाक्षी जगच्चक्षुः पुण्यचारित्रकीर्तनः कोटिमन्मथसौन्दर्यो जगन्मोहविनिग्रहः मन्दस्मिततमो गोपो गोपिकापरिवेष्टितः हुल्लारवीन्द्रनयनः चाडुरान्ध्रनिषूदनः इन्दीवरदलश्यामो बहिर्बर्हावतंसकः मुरलीनीनदाल्यादो दिव्यमाल्याम्बराश्रयः शुकपोलयुगः शुभ्रू युगलः सुललाटकः कम्बुग्रीवो विशालाक्षो लक्ष्मीवान् शुभलक्षणः पीनवक्षाश्चतुर्बाहु चतुर्मूर्तिस्त्रिविक्रमः कलङ्करहितः शुद्धः दुष्टशत्रुनिबर्हणः किरीटकुण्डलधरः कटकाङ्गदमण्डितः मुद्रिकाभरणोपेतः कटिसूत्रविराजितः मञ्जीररज्जितपदः सर्वाभरणभूषितः विन्यस्तपादयुगलो दिव्यमङ्गलविग्रहः गोपिकानयनानन्दः पुण्यचन्द्रनिभाननः समस्तजगदानन्दः सुन्दरो लोकनन्दनः यमुनातीरसञ्चारी राधामन्मथवैभवः गोपनारीप्रियोदान्तो गोपीवस्त्रापहारकः शृङ्गारमूर्तिः श्रीधाम तारको मूलकारणं सृष्टिसंरक्षणोपायः क्रूरासुरविभञ्जनः नरकासुरहारी च मुरारिवैरिमर्दनः आदितेयप्रियो दैत्य भीकरश्चेन्द्रशेखरः जरासन्धकुलध्वंसी कंसारातिः सुविक्रमः पुण्यश्लोकः कीर्तनीयो यादवेन्द्रो जगन्नुतः रुक्मिणीरमणः सत्यभामा जाम्बवती प्रियः मित्रविन्दानाग्नजिति लक्ष्मणासमुपासितः सुधाकरकुले जातो अनन्तप्रबलविक्रमः सर्वसौभाग्यसम्पन्नो द्वारकायामुपस्थितः भद्रासूर्यसुतानाथो लीलामानुषविग्रहः सहस्रषोडशस्त्रीशो भोगमोक्षैकदायकः वेदान्तवेद्यः संवेद्यो वेद्यो ब्रह्माण्डनायकः गोवर्धनधरो नाथ गोवर्धनधरो नाथः सर्वजीवदयापरः मूर्तिमान् सर्वभूतात्मा आर्तत्राणपरायणः सर्वज्ञः सर्वसुलभः सर्वशास्त्रविशारदः सर्वगुणैश्वर्यसम्पन्नो पूर्णकामो धुरन्धरः महानुभावः कैवल्यदायको लोकनायकः आदिमध्यान्तरहितः शुद्धसात्विकविग्रहः असमानः समस्तात्मा शरणागतवत्सलः उत्पत्तिस्थितिसंहार कारणं सर्वकारणं गम्भीरः सर्वभावज्ञः सच्चिदानन्दविग्रहः विश्वक्सेनः सत्यसङ्घः सत्यवान् सत्यविक्रमः सत्यव्रतः सत्यसंज्ञः सर्वधर्मपरायणः आपन्नार्तिप्रशमनो द्रौपदीमानरक्षकः कन्दर्पजनकः प्राज्ञो जगन्नाटकवैभवः भक्तिवैश्यो गुणातीतः सर्वैस्सर्वप्रदायकः दमघोषसुतद्वेषी बाणबाहुविखण्डनः भीष्मभक्तिप्रदो दिव्यः कौरवान्वयनाशनः कौन्तेयप्रियबन्धुश्च पार्थश्चन्दनसारथी नारसिंहो महावीरः स्तम्भजातो महाबलः प्रह्लादवरदः सत्यो देवपूज्यो भयङ्करः उपेन्द्र इन्द्रावर्जो वामनो बलिबन्धनः
गजेन्द्रवरदः स्वामी सर्वदेव नमस्कृतः शेषपर्यङ्कशयनो वैतनेयरथोजयी अव्याहत बलैश्वर्य सम्पन्नः पूर्णमानसः योगेश्वरेश्वरः साक्षी क्षेत्रज्ञो ज्ञानदायकः योगी हृत्पङ्कजावासो योगमाया समन्वितः नादबिन्दुकलातीत चतुर्वर्गफलप्रदः सुषुम्नामार्गसञ्चारी देहस्यान्तसंस्थितः देहस्यान्तरसंस्थितः देहेन्द्रियमनः प्राण साक्षी चेतः प्रसादकः सूक्ष्मः सर्वगतो देही ज्ञानदर्पणगोचरः तत्त्वत्रयात्मको व्यक्तः कुण्डली समुपाश्रितः ब्रह्मणः सर्वधर्मज्ञः शान्तो दान्तो गतक्लमः श्रीनिवासः सदानन्दो विश्वमूर्तिर्महाप्रभु सहस्रशीर्षाणपुरुषः सहस्राक्षसहस्रपात् समस्तभुवनाधारः समस्तप्राणरक्षकः समस्तसर्वभावज्ञो गोपिकाप्राणवल्लभः नित्योत्सवो नित्यसौख्यो नित्यश्रीर्नित्यमङ्गलः विहार्चितो जगन्नाथः श्रीवैकुण्ठपुराधिपः पूर्णानन्दघनीभूतो गोपवेशधरो हरिः कलापकुसुमश्यामः कोमलः शान्तविग्रहः गोपाङ्गनावतोऽनन्तो वृन्दावनसमाश्रयः वेणुवादरतः श्रेष्ठो वेदानां हितकारकः बालक्रीडासमासक्तो नवनीतस्य तस्करः गोपालकामिनीजारः चोरजारशिखामणिः परं ज्योतिपराकाशः परावासः परिस्फुटः अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः सप्तकोटिमहामन्त्र शेखरो देवशेखरः विज्ञानज्ञानसन्धान तेजोराशिर्जगत्पतिः भक्तलोकप्रसन्नात्मा भक्तमन्दारविग्रहः भक्तदारिद्र्यदमनो भक्तानां प्रीतिदायकः भक्ताधीनमनः पूज्यो भक्तलोकशिवङ्करः भक्ताभीष्टप्रदः सर्व भक्ताघोगनिकृन्तनः अपारकरुणासिन्धु भगवान् भक्ततत्परः।